नियतिकृत नियम रहितां ह्लादैकमयीमनन्य परतन्त्रां नवरस रुचिरां निर्मितिमादधति भारती कवेर्जयति। काव्य प्रकाशे दशमोल्लासे अर्थालंकाराणां निरूपणं तत्र अद्य उत्प्रेक्षा अलंकारः विचारणीयः अस्ति। उपमेयोपमायाः निरूपणाद् अनन्तरं उत्प्रेक्षायाः लक्षणम् एवं प्रोक्तम्। संभावनमथोत्प्रेक्षा प्रकृतस्य परात्मना। अथ तदनन्तरम् यत्र साधर्म्यं वाच्यं भवति तो वाच्य साधर्म्याः ये अलंकाराः सन्ति उपमा अनन्वयः उपमेयोपमा च तो एतान् वाच्य साधर्म्यान् अलंकारान् निरूप्य इदानीं तान् अलंकारान् निरूपयति यत्र साधर्म्यं वाच्यं न भवति व्यंग्यं भवति अथवा लक्ष्यं भवति। तत्र प्रथमः अलंकारः उत्प्रेक्षा वर्तते। उद उपसर्गः प्र उपसर्गः ईक्ष दर्शने इति धातोः गुरोश्च हलः इति सूत्रेण अंग प्रत्ययः उत्प्रेक्षा उत्कटा इच्छा उत्प्रेक्षा इति अन्वर्थम नाम वर्तते। उत्प्रेक्षा उच्यते। किम उत्प्रेक्षा उच्यते तो यत संभावनम यत इति संभावनम इति पदेन अन्वितं भवति। यत् पदेन उद्देश्यस्य निर्देशः भवति। यत् शब्दयोगे प्राथम्यं तदुद्देश्यस्य लक्षणम् इत्यादि प्रोक्तं वर्तते। तो यत् संभावनं वर्तते। संभावनं नाम उत्कटकोटिकः संशयः इति गतदिने प्रतिपादितम्। एकस्मिन् धर्मिणि यदि एकः धर्मः उत्कटतया प्रतीयते तदा उत्कटैककोटिकः यः संशयः ससंभावनं संभावना वा उच्यते। यथा नायिकायाः मुखे मुखत्वस्यापि भानं भवति
एवं तत्र कविना चंद्रत्वस्यापि वर्णनं क्रियते। मन्ये मुखं चंद्रः अस्ति इति वाक्येन मुखे मुखत्वधर्मस्य चंद्रत्वधर्मस्य च प्रतीतिः भवति। मुखरूपं धर्मी, मुखरूपः धर्मी पदार्थः एकः एव। अत्र चंद्रत्वरूपः धर्मः उत्कटरूपेण प्रतीयते। मन्ये मुखं चंद्रः वर्तते, संभाव्यते यत् चंद्रः एव अयम् अस्ति। मुखत्वापेक्षया चंद्रत्वस्य उत्कटतया भानं भवति। अयम् उत्कटकोटिकः यः संशयः स संभावनम् उत्प्रेक्षा। तर्हि केन कस्य संभावनम्? तर्हि उच्यते प्रकृतस्य समेन। सम शब्देन अत्र उपमानं गृह्यते। तर्हि प्रकृतस्य समेन उपमेयस्य समेन उपमानेन यत् वर्तते संभावनम्, तत् संभावनम् उत्प्रेक्षा उच्यते। अत्र प्रकृतपदस्य प्रयोगः प्रकृतपदेन उपमेयं मुख्यरूपेण ग्राह्यं समपदेन उपमानम् इति अग्रे वृत्तौ उक्तं। समेन उपमानेन। अत्र प्रकृते उपमानस्य तादात्म्येन संभावनं भवति। उपमानस्य उपमेये तादात्म्यं वर्तते, अभेदः वर्तते, तत्र भेदः अपि भासते। काव्य प्रकाश दर्शनेन अग्रिमेन उदाहरणेन च प्रतीयते यत् काव्य प्रकाशकारः तादात्म्येनैव संभावनम् उत्प्रेक्षां स्वीकरोति। किन्तु पंडितराजः यः वर्तते स संबंधान्तरेण समवायादिना अपि संभावनम् स्वीकरोति। अतएव रसगंगाधरे उक्तम् अस्ति तद्भिन्नत्वेन तद्भाववत्वेन वा प्रमितस्य पदार्थस्य रमणीय तद्वृत्ति तत्समानाधिकरणान्यतर तद्धर्म संबंध निमित्तकम् तत्वेन तद्वत्वेन च संभावनम् उत्प्रेक्षा भवति। अत्र तद्वत्वेन इत्यनेन समवायादिः धर्मेण समवायादिना संबंधेन संभावनम् अभिप्रेतम्। तत्वेन इत्यनेन अभेदेन तादात्म्येन इति अर्थः कृतः वर्तते। एष विषयः अन्यः
उत्प्रेक्षा विषयाः अनेके विचाराः अन्यत्र सन्ति, अत्र तु प्रकृतः काव्यप्रकाशः, अतः स एव अनुश्रीयते। अत्रापि काव्यालंकार प्रस्तावात् चमत्कारी आह्लादकम् इति विशेषणम् अकथितम् अपि आगच्छति। यथा उपमालंकार लक्षणे भेदे चमत्कारी सादृश्यम् साधर्म्यम् उपमा इति उक्तम्, तथैव अत्र प्रकृतस्य समेन उपमानेन यत् चमत्कारी संभावनं वर्तते, उत्कटकोटिकः संशयः यः वर्तते, स उत्प्रेक्षा शब्देन कथ्यते इति लक्षणं संपन्नं भवति। प्रकृतस्य समेन चमत्कारी संभावनम् उत्प्रेक्षा, एतेन यत्र चमत्कारी आह्लादजनकं संभावनं न भवति, तत्र संभावनं तु अस्ति, किन्तु अलंकारत्वं तत्र न स्वीक्रियते। यथा केनचित् उच्यते, मन्ये अनेन स्थाणुना भाव्यम्। अत्र लोकेपि एतादृशं संभावनं भवति कि अयं पुरोवर्ती यः कश्चन विशालः तदाकारः पदार्थः स मन्ये स्थाणुः स्यात्, अन्यः अपि तादृशः पुरुषः भवितुम् अर्हति। अथवा स्थाणुः एव तत्र भवितुम् अर्हति, किन्तु अंधकारेण तत्र स्थाणुतादात्म्यस्य संभावनं भवति। अतः अत्र अलंकारत्वं न, तेन चमत्कारी एव संभावनम् उत्प्रेक्षा इति अर्थः। अत्रापि संभावनायाः निमित्तं किमपि भवेत्। लोके संभावनायाः निमित्तं भवति यथा पुरुषस्य उच्चैस्त्वं भवति, स्थूलत्वं भवति, तथैव स्थाणौ अपि उच्चैस्त्वं स्थूलत्वम् इत्यादयः धर्माः यदा भवन्ति, तदैव तत्र संभावना भवति। तो साधारणः धर्मः उभयोः अपेक्षितः अस्ति, किन्तु असौ साधारण धर्मः स्थूलत्वादि रूपः लोक प्रसिद्धः स यह भवति तन्निमित्तकं संभावनम् अलंकारत्वेन गणयितुं न शक्यते। अतः रमणीयः यः धर्मः यस्य ज्ञानेन लोकोत्तरः आह्लादः जायते,
स धर्मः सोऽर्थः रमणीयः भवति। तो रमणीय धर्म निमित्तकम यत् संभावनम तदेव उत्प्रेक्षा अलंकार पदवाच्यम भवति। तर्हि लक्षणम एवं पर्यवसन्नम भवति। प्रकृतस्य समेन उपमानेन यत् रमणीय धर्म निमित्तकम रमणीयम चमत्कारी आह्लादकम संभावनम तत्संभावनम उत्प्रेक्षा उच्यते। अत्र एकः प्रश्नः भवति, संभावनं वर्तते ज्ञान विशेषः एवं स्मृतिः वर्तते ज्ञान विशेषः, संदेहोऽपि ज्ञान विशेषः। ज्ञानम् आत्मनः धर्मः भवति। तर्हि संभावनं यत् वर्तते तत् न्यायदृशा आत्मधर्मः वर्तते। अत्र शब्द प्रतिपाद्यः यः अर्थः तदर्थधर्मः कथं भवितुम् अर्हति। अलंकाराः शब्दगताः अर्थगताश्च सन्ति। अलंकार सामान्य लक्षणे प्रोक्तम् अस्ति यत् उपमादयः अलंकाराः अर्थे तिष्ठन्ति। तो अर्थे विद्यमानाः एते अर्थद्वारा तं रसं जातुचित उपकुर्वन्ति। तर्हि संभावनं ज्ञान विशेषः अस्य तु आत्मनि सद्भावः। अर्थधर्मत्वं कथं केन संबंधेन। तर्हि आलंकारिकाः वदन्ति विषयता संबंधेन ज्ञानम् अपि विषये तिष्ठति इति न्यायादि शास्त्र सम्मतं वर्तते। तो विषयतया अर्थे विषयतया अर्थे विद्यमानं चमत्कारी रमणीय धर्म निमित्तकम प्रकृतस्य समेन यत् संभावनं सा उत्प्रेक्षा। सा इति विधेयानुसारेण सा इति वक्तुं शक्यते। तो सा उत्प्रेक्षा। एवं उत्प्रेक्षायाः लक्षणस्य निष्कर्षः यः नानाटीकासु विकीर्णः वर्तते। इदानीम् उत्प्रेक्षालंकारः उदाह्रियते। उन्मेषमयो मम न सहते जातिवैरी निशायाम् इंदोरिंदी वरदलदृशा तस्य सौंदर्य दर्पः नीतः शांतिं प्रसभमनया वक्त्रकान्त्येति हर्षात् लग्नामन्ये ललिततनुते पादयोः पद्मलक्ष्मीः। अत्र
कश्चन नायकः नायिकाम् उपश्लोकयति नायिकायाः चाटुतां करोति असौ कथयति हे ललित तनु ललिता वर्तते रमणीया लावण्यमयी तनुः शरीरम यस्याः वर्तते सा ललित तनुः। हे रमणीय शरीरे हे ललित संहनने हे ललित तनु लग्ना लग्ना अस्ति संसक्ता वर्तते संबद्धा वर्तते। मन्ये अहम मन्ये संबद्धा वर्तते लग्ना लगे संगे इति भ्वादिस्थस्य धातोः लग्ना इति तप्रत्यये रूपम्। तो लग्ना वर्तते का लग्ना अस्ति तो पद्मलक्ष्मीः। पद्मस्य कमलस्य या लक्ष्मी वर्तते शोभा सा लग्ना। कुत्र लग्ना तो पादयोः कस्याः ते पादयोः। हे ललित तनु तव चरणयोः पादयोः पद्मलक्ष्मीः लग्ना संबद्धा। मन्ये पद्मलक्ष्म्या तव चरणौ प्रणतौ। कस्मात् कारणात् तो हर्षात्। यदा हर्षः भवति आनन्दः तदा आनन्दात् श्रद्धातिरेकात् वयं कस्यचित् चरणयोः लग्नाः भवामः। तो हर्षात् आनन्दात् एषा पद्मलक्ष्मीः। पद्मस्य या सुंदरता वर्तते कमलस्य यत् सौंदर्यं वर्तते सौंदर्यम् इति कथने चमत्कारः नास्ति। लक्ष्मी इति कथने स्त्रीत्वं तत्र प्रतीयते। कवयः सत्यपि पुल्लिंगादि शब्दे यदि उपलब्धश्चेत् स्त्रीलिंगम एव प्रयुञ्जते। स्त्री इति नाम यत् वर्तते शब्दः एव वस्तुतः रमणीयः वर्तते। एतादृशः अभिप्रायः अभिनवगुप्तेन लोचने प्रकटितः अस्ति। तो हर्षात् लग्ना। तर्हि प्रश्नः पद्मलक्ष्म्याः हर्षस्य हेतुः कः वर्तते। तर्हि उच्यते इति अत्र शब्दः हेतौ वर्तते। अस्मात् हेतोः अस्मात् कारणात् हर्षः जातः पद्मलक्ष्म्याम्। तो कस्मात् कारणात् इति प्रतिपाद्यते। पद्मलक्ष्मीः विचारितवती अयं यः चन्द्रः वर्तते स मम उन्मेषं मम विकासं कदापि न सहते। प्रसिद्धि अस्ति सूर्यप्रकाशेनैव पद्मस्य विकासः भवति। पद्मस्य लक्ष्मीः भवति सुन्दरता भवति। अतः पद्मस्य लक्ष्मीः
विचारितवती यत अयम जः चंद्रः वर्तते स चंद्रः जन्मना एव मम वैरी वर्तते। सहजः शत्रुः कृत्रिमः शत्रुः भवति, सहजः शत्रुः भवति। तो सहजः जः शत्रुः वर्तते जाति वैरी यह अयम वर्तते जह इंदुः मम उन्मेषम न सहते मम विकासम न सोढुं शक्नोति कदा निशायां चंद्रः मामकीनं विकासम न सहते यतः असौ जाति वैरी। तो यह जाति वैरी जात्या शत्रुः सहजः शत्रुः वर्तते सह निशायां मम उन्मेषम न सहते तस्य शत्रोः सहज शत्रोः यः सौंदर्य दर्पः आसीत् चंद्रः विचारयति स्म यत् अहमेव लोकत्रये सुंदरः। तो सौंदर्यजन्यः दर्पः तत्र आसीत्, सौंदर्यजन्यः अहंकारः तत्र आसीत्। स सौंदर्यदर्पः शान्तिं नीतः, शान्तिं प्रापितः शमितः। तो तस्य इंदोः तस्य चंद्रस्य सौंदर्यदर्पः शान्तिं नीतः शमितः विनाशितः। कथं प्रसभं बलात् विनाशितः। कया विनाशितः तर्हि इंदीवरदलदृशा। इंदीवरं नीलकमलं वर्तते तस्य यत् दलं तद्वत् दृशौ यस्याः इंदीवरदलतुल्यौ इंदीवरदलतुल्ये दृशौ नेत्रे यस्याः सा इंदीवरदल दृक् तया इंदीवरदलदृशा तस्य इंदोः सौंदर्यदर्पः प्रसभं बलात् शान्तिं नीतः। शमने बल सौंदर्य दर्पस्य विनाशने करणं किम् आसीत् साधनं तर्हि उच्यते वक्त्रकान्त्या। मुखस्य कान्त्या वक्त्रस्य कान्त्या कया कान्त्या त अनया। इदं शब्देन मुखकान्तेः प्रत्यक्ष विषयता प्रतिपाद्यते कि मम प्रत्यक्ष विषयी भूता या वर्तते तव मुखकान्तिः। तो अनया मुखकान्त्या शान्तिं नीतः सौंदर्य दर्पः। अस्मात् कारणात् पद्मलक्ष्म्यां हर्षः जातः। लोके दृश्यते यः शत्रुः भवति निरन्तरं मां पीडयति तस्य शत्रोः दर्पः यदि केनचित् शूरेण शान्तिं नीयते तदा अहमपि अन्यः अपि तं प्रति प्रणामं कुर्मः कि अहं पदयोः ते पतामि अतीव हर्षः यत् अद्य मम वर्तते यत् मामकीनः यः वर्तते शत्रुः तस्य दर्पः शमितः विनाशितः।
तो एवं यह जाति वैरी मम उन्मेषम निशायाम न सहते तस्य इंदोः सौंदर्य दर्पः इंदीवरदलदृशा अनया वक्त्र कांत्या प्रसभम शांतिम नीतः इति ज्ञानेन यह हर्षः तस्मात् कारणात् अहं मन्ये तव पादयोः पादलक्ष्मीः लग्ना इति पद्यस्य अभिप्रायः वर्तते। नायिकायाः चरणौ रक्तवर्णौ स्वभावतः एव रक्तवर्णौ अस्तः तत्र चरणयोः पद्मलक्ष्मीः पद्मस्य लक्ष्मीः इव लक्ष्मीः सौंदर्यमिव सौंदर्यं स्वाभाविकं वर्तते। तो पद्मलक्ष्मीः तत्र स्वभावेनैव लग्ना वर्तते यतो हि पद्मसदृशौ तस्याः पादौ। किन्तु यत्र हर्षहेतुकत्वेन पादयोः लग्नत्वं संबंधः संभावितः वर्तते। तव चरणयोः पद्मलक्ष्मीः किम स्वाभाविकी वर्तते अथवा हर्ष कारणात् लग्ना वर्तते। तर्हि अत्र पद्म लक्ष्मी कर्तृकं यत् वर्तते लगनम संबंधः तस्मिन् संबंधे हर्षजन्यत्वं संभाव्यते। पद्मलक्ष्म्याः यः स्वाभाविकः तत्र संबंधः तस्मिन् संबंधे हर्षजन्यत्वं संभावितम् अस्ति इति हेतुत्प्रेक्षा यत्र वर्तते उत्प्रेक्षायाः नैके भेदा भवन्ति। धर्मोत्प्रेक्षा धर्म्युत्प्रेक्षा हेतुत्प्रेक्षा फलोत्प्रेक्षा अत्र वर्तते हेतुत्प्रेक्षा उच्यते। यतो हि पादयोः स्वाभाविके पद्म लक्ष्मी कर्तृक लगने हर्ष हेतुकत्वं हर्षजन्यत्वं संभावितं वर्तते। अस्तु इदानीं प्रकृतस्य समेन यत् इति यदुक्तं तस्य लक्षणस्य अत्र संगमनं कर्तव्यम्। अत्र स्वाभाविकी या पद्मलक्ष्मी वर्तते सा अन्या वर्तते। या नायिकायाः चरणारविन्दयोः अस्ति सा यत्र प्रकृता वर्तते। नायिका चरणनिष्ठा स्वभावतः संबद्धा लग्ना पद्मलक्ष्मी अत्र
प्रकृता उपमेय भूता वर्तते। एवं हर्ष हेतुक संबंधवती पद्मलक्ष्मी अन्या वर्तते हेतु भेदात्। तर्हि अत्र नायिकायाः चरणयोः सहजा वर्तते पद्मलक्ष्मी, सा पद्मलक्ष्मी हर्ष हेतुक संबंधवत्या पद्मलक्ष्म्या संभाविता वर्तते। हर्ष हेतुक संबंधवत्याः लक्ष्म्याः तादात्म्येन अत्र संभावनम् स्वाभाविक पादलक्ष्म्या वर्तते। अतः उत्प्रेक्षा वर्तते। तव पादयोः सहजा पादलक्ष्मी हर्ष हेतुक लगन क्रिया कर्त्री लक्ष्म्यभिन्ना इव अस्ति। एवं अत्र स्वाभाविकी पादलक्ष्मी प्रकृता वर्तते उपमेय भूता, तस्याः तस्यां वा हर्ष हेतुक संबंधवत्याः पद्मलक्ष्म्याः संभावनम् अस्ति। एवं तादात्म्येन यत्र उत्प्रेक्षा भवति। किंतु पंडित राजादि मते स्वाभाविक पद्मलक्ष्म्यां हर्ष हेतुक लगन कर्तृत्वं संभावितं वर्तते इति अन्यः विचारः अस्ति। एवं हेतुत्प्रेक्षा एषा उच्यते एतत् उदाहृतम्। पुनः अपरम् उदाहरणं प्रस्तौति। लिम्पतीव तमोङ्गानि वर्षतीव अंजनं नभः असत्पुरुष सेवेव दृष्टिः विफलतां गता। इदं पद्यं मृच्छकटिके तमो वर्णने वर्तते, अंधकार वर्णने वर्तते। अत्र उच्यते तमः यत् वर्तते अंधकारः, सोऽन्धकारः तमः अंगानि लिम्पति इव, लेपनं करोति इव। एवं नभः यः वर्तते तन्नभः मन्ये अंजनं वर्षति, कज्जलं वर्षति। एवं अत्र तमः कर्तृकम् अंगकर्मकं लेपनं यत् वर्तते तत् अत्र उपमानभूतम् अस्ति। तस्य संभावनं यत्र वर्तते कुत्र, तर्हि व्यापने वर्तते। अत्र कविना लिम्पति इति पदं प्रयुक्तम्। लेपनं
द्रव पदार्थ कर्णकम भवति, सजल गोमयेन लेपनं भवति, सुधया चूना इत्यादिना लेपनं भवति। किंतु तमः यः वर्तते असौ लेपनं कर्तुं न प्रभवति। अतः अत्र लक्षणा आश्रीयते, तेन लिम्पति इति विषयीबोधकेन पदेन विषयः यः वर्तते आरोपस्य आश्रयः व्यापनम्, व्यापन क्रिया या वर्तते सा व्यापन क्रिया अत्र प्रकृतायस्ति। वस्तुतस्तु तमः अंगानि व्याप्नोति, अंधकारः अंगैः संबध्यते, अंगानि अंगैः संयुक्तं भवति तमः। यद्यपि अंधकारः यः वर्तते स तु तेजसः अभाव रूपः न्यायमते वर्तते, अतः अंगैः सह तस्य संयोगः तु न संभवति। किंतु साहित्यिकानां कृते सर्वं ग्राह्यं सर्वं दर्शनं यथा विषयं ग्राह्यं भवति, अतः तमः द्रव्यम् अपि मन्यते। वेदांति प्रभृतिभिः तर्हि अत्र वस्तुतः अस्ति तमः अंगानि व्याप्नोति, तर्हि तमः कर्तृकम् अंगाभिन्न कर्मकं यत् वर्तते व्यापनम्, तस्मिन् व्यापने लेपनस्य संभावना वर्तते। तो लेपनम अत्र समपदवाच्यम अस्ति उपमानम। तमः कर्तृके अंग कर्म के लेपने व्यापनस्य, तमः कर्तृकांग कर्मक व्यापनस्य तादात्म्येन अभेदेन संभावनम अत्र अस्ति। पुनः वर्षति इव अंजनम नभः, नभः अंजनम न वर्षति, कज्जलम न वर्षति। किंतु अत्र नभो भिन्न कर्तृकम अंजन कर्मकम यत् वर्षणम वर्तते तत् वर्षणम तादात्म्येन संभावितम अस्ति अधः प्रसरणे, अर्थात अंजनाकारम यत् वर्तते तमः तत् अधः प्रसरति इति अस्ति। तमः कर्तृके अधः प्रसरणे नभः कर्तृकांजन वर्षणम अत्र संभावितम वर्तते। तमः अधः प्रसरति, तमसः अधः प्रसरणे नभसा अंजनस्य वर्षणम अत्र तादात्म्येन संभावितम अस्ति। उत्तरार्धे तु उपमा वर्तते
कि असतः पुरुषस्य सेवा यथा निष्फला भवति तथा दृष्टि या वर्तते नेत्रम यत् वर्तते तत् विफलम अभवत। तो असतः पुरुषस्य सेवा इव दृष्टि विफलताम गता। पूर्वश्लोके मन्ये इति पदम उत्प्रेक्षायाः वाचकं द्योतकं वा अस्ति। अत्र इव पदं यत् वर्तते तत् इव पदं संभावनायाः द्योतकम् अस्ति। अत्र इव शब्दस्य अर्थः संभावना वर्तते। अत्र उपमा सादृश्यम वा इवार्थः स्वीकर्तुं न शक्यते। धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रे भाष्ये अभिहितं वर्तते। न हि तिङन्तेन उपमानम् अस्ति। कैयटः तत्र वदति तिङन्त समभिव्याहृतः इव शब्दः संभावनार्थकः एव भवति, किन्तु तत्र संभावनार्थकः इव शब्दः भवति। दंडिना प्रतिपादितं वर्तते न हि तिङन्तेन उपमानम् अस्ति। अस्य अर्थः वर्तते तिङन्त बोध्यः यः भवति कर्ता सकर्ता उपमानं भवितुं नार्हति। दंडिनः श्लोकः एकः वर्तते कर्ता यद्युपमानं स्यात् न्यग्भूतोऽसौ क्रियापदे स्वक्रियासाधनव्यग्रह नालमन्यद् व्यपेक्षितुम्। अत्र एवं भवति लिम्पति इत्यत्र लिप उपदेहे इति धातुः अस्ति। अग्रे तिङ् प्रत्ययः वर्तते। तत्र लिप धातोः अर्थः द्रवेण स्थगनानुकूलः व्यापारः। द्रव पदार्थेन भूम्यादेः आच्छादनं यथा भवेत् तर्हि आच्छादनजनकः व्यापारः अस्ति। तिङ् पदेन यत्र कर्ता बोध्यते कर्तरी अत्र वर्तते लकारः। तर्हि एवं अर्थः कथं न कर्तुं शक्यते। लेपन कर्ता यः वर्तते तल्लेपन कर्ता इव अस्ति तमः। एवं वर्षण कर्ता इव वर्तते। नभ अत्र तमः कर्तृकम् अधः प्रसरणम् यदस्ति तो अधः प्रसरण कर्त्री यत् वर्तते तमः तत् अंजन वर्षण कर्त्री नभः इव अस्ति। तर्हि कर्ता एव तिङ्वाच्यः कर्ता एव अत्र उपमानत्वेन ग्राह्यः। इव शब्दः सादृश्य वाचकत्वेन स्वीकरणीयः इति प्रश्नः जातः। तर्हि दण्डिना उक्तं यत्
तिङ्वाच्यः यः कर्ता भवति असौ कर्ता धात्वर्थ क्रियायां विशेषणं भवति। तो एकत्र यत् विशेषणं भवति एकस्मिन् पदार्थे यः पदार्थः विशेषणेन अन्वितः तस्य पदार्थस्य विशेषणत्वेन अन्यत्र अन्वयः नियमविरुद्धः वर्तते। तिङ्वाच्यः कर्ता धात्वर्थ क्रियायां विशेषणीभूतः अतः असौ तिङ्वाच्यः कर्ता ईवार्थे साधर्म्ये विशेषणं भवितुं नार्हति इति तस्य दण्डीवचनस्य अभिप्रायः वर्तते। तिङ्वाच्यः कर्ता स्वक्रिया साधन व्यग्रह अर्थात को स्वक्रिया साधनत्वेन तत्र व्यग्रह वर्तते विशेषणीभूतः असौ वर्तते। अतः पुनः ईवार्थ सादृश्ये तस्य अन्वयः न भवितुम् अर्हति। अतः न हि तिङन्तेन उपमानम् अस्ति इत्यस्य अभिप्रायः दण्डिना उक्तः यत् कर्त्रा उपमानं न हि तिङन्तेन उपमानम् अस्ति अर्थात तिङन्तवाच्येन कर्त्रा कर्मणा वा सादृश्यम् उपमा न भवति। तिङ्वाच्यः कर्ता उपमानं भवितुं नार्हति यतो हि उपमानं सादृश्ये विशेषणं भवति। अतः अत्र इव तिङन्त समभिव्याहृतः यत्र भवति इव शब्दः तत्र उत्प्रेक्षा एव स्वीक्रियते। हाँ, तिङन्त वाच्या यदि क्रिया भवति तो क्रिया तु प्रधानभूता भवति। अतः सा तु उपमानं भवितुम् अर्हति। यथा देवदत्तः रोदिति इव गायति। तो देवदत्त कर्तृकम् देवदत्ता भिन्न कर्तृकम् यत् वर्तते रोदनम् तद् रोदनम् गायनम् इव वर्तते तत्कर्तृक गायनम् इव वर्तते। तो अत्र धात्वर्थः यः वर्तते असौ तु उपमानं भवितुम् अर्हति। अत्र अनेके नाना विचाराः सन्ति। अतः तत्राधिकं न विचार्यते। किन्तु एतावदेव अस्माभिः ज्ञातव्यं यत् तिङन्त पदेन संबद्धम इव पदम संभावनां बोधयति। अतः यत्र तिङन्त पद संबद्ध इव शब्दः तत्र उत्प्रेक्षा निस्संदेह रूपेण प्रायः वक्तुं शक्यते। एवं इव पदं यत्र हेत्वादिभिः सह दीयते तो हर्षाल्लग्ने ललित तनुते अत्र हर्षादिव इति यदि उच्यते तर्हि अत्रापि इव पदं संभावनायाः द्योतकं भवति। एवं यत्र उपमानं प्रसिद्धं न भवति अप्रसिद्धोपमान संबद्धः
यत्र इव पद शब्दः भवति तत्रापि असौ उत्प्रेक्षायाः बोधकः भवति इति स्वीक्रियते। मम्मटेन उक्तम् इत्यादौ व्यापनादि अर्थात तमः कर्तृक अंग कर्मक लेपनम जत वर्तते, तो लेपनादि रूपतया मने लेपन रूपेण अत्र व्यापनादि संभावितम। अत्र व्यापनादि इत्यत्र आदिपदेन अधः प्रसरणम ग्राह्यम। तो व्यापनम अधः प्रसरणम च अत्र लेपनेन एवं च वर्षणेन संभावितम अत्र वर्तते। एवं मम्मटस्य कथनस्य प्रतीयते यत् व्यापार मुख्य विशेष्यक एव शाब्दबोधः मम्मटेन स्वीकृतः अस्ति। किंतु रसगंगाधरे अत्र व्यापन कर्तरि तमसि लेपन कर्तृत्वं संभावितम् न्यायमतम् अनुसृत्य लेपन कर्तृत्वं लेपन कृतिः या वर्तते सा तमसि संभाविता वर्तते, सा समवाय संबंधेन संभाविता वर्तते, न तु तादात्म्येन। एवं च अधः प्रसरण कर्तरि तमसि अंजन कर्मक वर्षण कर्तृ भिन्न नभस्त्वस्य संभावनं कृतं वर्तते। एवमादयः अत्र अनेके विचाराः सन्ति। तर्हि मन्ये शंके ध्रुवं प्रायः नूनम इत्यादयः शब्दाः यत्र भवन्ति, मन्ये मुखं चन्द्रः, नूनं मुखं चन्द्रः, ध्रुवं मुखं चन्द्रः, एवं च तिङन्त समभिव्याहृतः यत्र इव शब्दः, तथैव हेत्वादि पद समभिव्याहृतः इव शब्दः, एवं च अप्रसिद्धोपमान समभिव्याहृतः जः इव शब्दः। तत्र सर्वत्र उत्प्रेक्षाद्योतकत्वम् उत्प्रेक्षाबोधकत्वं भवति इव शब्दस्य। तत्रोत्प्रेक्षा स्वीकरणीया भवति। एवं अत्र अनेके विचाराः सन्ति। तर्हि पूर्वम् अत्र हेतुत्प्रेक्षा दत्ता, अत्र लिम्पतीव तमोङ्गानि इत्यत्र तादात्म्येन तु उभयत्र उत्प्रेक्षणं वर्तते। अत्र स्वरूपोत्प्रेक्षा वर्तते व्यापने, अत्र लेपन स्वरूपस्य उत्प्रेक्षा, अधः प्रसरणे लेपन स्वरूपस्य उत्प्रेक्षा वर्तते। एवं अद्य एतावदेव, पुनः अग्रिमे दिने अद्य एतावदेव।